అందుకుంటా నంటున లేచి కూచుంది భోగి కురులు దిద్దేరు ఒకరొకరు నగములు నగుకుంటా నంటున లేచి కూచుంది భోగి కురులు దిద్దేరు ఒకరొకరు తదితో బాగాలి అనే తదితో బాగాలి అనే మొగరుడే కస్తూరి ఉండని सूत्रं तस्मै समस्त वेदार्थ विदे मनसे नमः प्रतिस्मृति पूर्णं शास्त्रगल्लालसङ्कलं विष्णुभक्तिरकं शुद्धं वन्दे श्रीमहानवम् अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिशक्त्याभ्यमानस्य महाजलौघस्य मध्ये परिभ्रामाणानाम् अनेककोटिब्रह्माण्डानां यगनवे पृथिव्यत्तेजवादिवाकाशाहङ्कारमदव्यक्ताख्य सप्तावर्णेरावृते अस्मिन् मादिब्रह्माण्डे आधारशक्ति श्रीवराह कुर्मानन्दाष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सुतल नितल प्रतल महातल सातल तलातल सप्तपादाक्ष सप्तलोकानाम् ऊर्ध्वभागे भूलोक भूर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् लोभागे महानारायणस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुंडरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्याष्टदिग्दण्डि सुण्डादण्डोत्तम्बिते अमरावती तेजावती संयमनी रक्षावती सिन्धुवती गन्धवत्तिलकावती यशोवती इति अष्टदेव उपरि विराजिते इन्द्राग्नि यमनिरति वर्णवायु कुबेरीशानाख्य अष्टलोकपालक परिपालिते लोकालोकचलवलयिते लवणेक्षुसुरा सर्पितदिक्षीरशुद्धोदकाख्य सप्तान्नोपरिवृते जम्बू प्लक्षकुशक्रविंश सागरान्मले पुष्करागाख्य सप्तद्वीपद्वीपते माहेन्द्रमले सह्यदृक्तमदृक्तमद्विन्द्यपर्यात्